योग्यता परीक्षा। रमापति नामकस्य गृहस्थस्य सुवर्चला नाम एका पुत्री। एषा बाल्ये एव मातृविहीना अभवत्। मातृविहीनाम् एताम् अद्वितीयां पुत्रीम् अत्यन्तप्रीत्या पालितवान् रमापतिः। इदानीं सुवर्चला प्राप्तवयस्का। एतस्याः विवाहार्थं रमापतिः वरान्वेषणम् आरब्धवान्। एवं स्थिते एकदा पार्श्वग्रामे स्थितः रमापतेः स्नेहितः वार्तां प्रेषितवान्। भवता सह विशेषतया वार्तालापः करणीयः अस्ति। अनारोग्यकारणतः अहं तत्र आगन्तुं न शक्नोमि, अतः त्वरया भवान् एव आगच्छतु इति। प्रातः प्रस्थाय रात्रौ प्रत्यागन्तुं शक्येत इति चिन्तयित्वा रमापतिः गन्तुम् उद्युक्तः। तद्दिने आकाशः मेघैः व्याप्तः आसीत्। अतः रमापतिः पुत्रीम् उक्तवान्, अद्य वृष्टिः आगच्छेत् एव, मम आगमने विलम्बः अपि भवेत्, भवती द्वाराणि पिधाय तिष्ठतु इति। भवान् मम विषये चिन्तां न करोतु, कार्यं समाप्य श्वः प्रातः अपि आगन्तुम् अर्हति भवान्। अहम् इतोपि बालिका न, भवान् निश्चिन्ततया गत्वा आगच्छतु इति उक्त्वा पितरं प्रेषितवती सुवर्चला। अन्धकारः व्याप्तः, रमापतिः न आगतवान्। सुवर्चला यद्यपि द्वाराणि पिधाय सुप्तवती, किन्तु निद्रां न प्राप्तवती। मध्यरात्रे केनचित् क्रियमाणः द्वारशब्दः तया श्रुतः। पिता एव आगतवान् स्यात् इति चिन्तयन्ती सुवर्चला द्वारपार्श्वे स्थितं वातायनम् उद्घाट्य बहिः दृष्टवती। बहिः मन्दं वर्षति स्म। वृष्ट्या आर्द्रः कश्चित् वृद्धः द्वारसमीपे स्थितः आसीत्। वातायनद्वारेण पश्यन्तीं सुवर्चलां सः वृद्धः दीनतया प्रार्थितवान्, भोः, अस्यां रात्रौ शयनार्थं किञ्चित् अवकाशं दत्त्वा उपकरोतु भवती। अज्ञातं ग्रामम् आगतवान् अस्मि। अग्रे गन्तुं न शक्नोमि, अस्वस्थः अपि अस्मि अहम् इति। सुवर्चला करुणया द्वारम् उद्घाटितवती। अन्तः आगच्छतु ताता इति वदन्ती दीपम् उद्दीपितवती च। वृद्धः अन्तः आगतवान्। सुवर्चला तस्मै धारणार्थं वस्त्राणि दत्तवती, शरीरमार्जनार्थं प्रोञ्छमपि दत्तवती। सः वृद्धः शरीरं मार्जयित्वा नूतनवस्त्राणि धृत्वा परितः पश्यन् पृष्टवान्, भवती अस्यां रात्रौ गृहे एकाकिनी तिष्ठति वा इति। सुवर्चला पितुः प्रवासवार्तां निवेद्य पृष्टवती, ताता, दाक्षिण्यं मास्तु, भवतः भोजनं समाप्तं वा इति। सः वृद्धः मन्दस्वरेण उक्तवान्, वस्तुतः वक्तव्यं चेत् अद्य मध्याह्ने अपि भोजनं न कृतं, तथापि चिन्ता नास्ति, एवमेव निद्रां करोमि इति। भोजनं विना निद्रा वा? आगच्छतु, पितुः निमित्तं सज्जीकृतः पाकः अस्ति एव इति वदन्ती सा तं पाकशालां नीतवती। पाकम् उष्णीकृत्य प्रीत्या परिवेशितवती। वृद्धः तृप्त्या भोजनं कृतवान्। सुवर्चला प्रकोष्ठे वृद्धनिमित्तं कटं प्रसार्य शय्यां सज्जीकुर्वती आसीत्। अकस्मात् शिरसि लघु ताडनं तया अनुभूतम् इव। झटिति सा शिरः उन्नीय दृष्टवती। तदा वृद्धः तीक्ष्णां छुरिकां प्रदर्शयन् कोपेन गर्जितवान्, भो, गृहे स्थितानि आभरणधनादीनि बद्ध्वा अथवा आनयतु, अन्यथा किमपि आचरति चेत् भवतीं निर्दयं यमसदनं प्रेषयिष्यामि इति। अकस्मात् प्रवृत्तया एतया घटनया स्तब्धा सुवर्चला पदद्वयं पृष्ठतः गतवती। अनन्तरं धैर्यम् आश्रित्य, आश्रयदात्र्याः विषये एव द्रोहमाचरति किल, चोरः चेदपि कृतघ्नः न भवति इति मया श्रुतमासीत्, भवते भोजनं दत्त्वा मया अपचारः कृतः इति उक्तवती। वृद्धः असहनां प्रदर्शयन्, किमिति, महोपकारं कृतवती भवती? यदि द्वारम् उद्घाटितं न स्यात् तर्हि भित्त्वा प्रविशेयम् एव,
भोजनं न परिविष्टं चेत् स्वयं स्वीकुर्याम्। सर्वम् उदरनिमित्तं। वृथा वादः किमर्थम्? मया यथा उक्तं तथा आचरतु। आभरणादीनि आनयतु अत्र इति पुनः उक्तवान्। भोजनं परिवेशयन्त्या मया एव अपराधः कृतः। अहं भवते स्वहस्तेन किमपि न ददामि। मां मारयति चेदपि चिन्ता नास्ति। भवान् धनमिच्छति चेत् तत्र प्रकोष्ठे पेटिकायां सर्वम् अस्ति। भवान् एव नयतु इति उक्तवती सा कोपेन। वृद्धः उत्साहेन प्रकोष्ठं प्रविष्टवान्। सुवर्चला विद्युद्वेगेन गत्वा द्वारं पिधाय द्वारशृङ्खलया कीलितवती। वृद्धः त्वरया प्रत्यागत्य द्वारम् आकृष्टवान्। हताशया निरन्तरं द्वारं ताडितवान्। वृद्धस्य दण्डनार्थं किमर्थं वा मध्यरात्रे ग्रामीणानां निद्राभङ्गः उत्पादनीयः? सूर्योदयानन्तरम् एतद्विषये चिन्तयामि इति विचिन्त्य सुवर्चला स्वप्रकोष्ठं गतवती। अल्पे एव काले निद्रां कृतवती च। उषः काले पुनः द्वारताडनशब्दः श्रुतः। पिता आगतवान् स्यात् इति द्वारम् उद्घाटितवती सुवर्चला। किन्तु द्वारे पिता न, अपि तु अमूल्यैः वस्त्राभरणादिभिः अलङ्कृतः कश्चन धनिकः युवकः स्थितः आसीत्। सुवर्चला तं दृष्ट्वा पृष्टवती, कः भवान्, कः अपेक्षितः इति। युवकः मन्दहासं प्रकटयन्, वृष्ट्या आर्द्रः कश्चन वृद्धः आश्रयम् इच्छन् अत्र आगतवान् वा इति पृष्टवान्। आम्, आगतवान्। अहं करुणया आश्रयं दत्त्वा भोजनं परिवेशितवती, किन्तु कृतघ्नः सः छुरिकया मां भाययन् आभरणानि आनेतुम् आदिष्टवान्। अहम् उपायेन तं प्रकोष्ठे बन्धने स्थापितवती। तदस्तु, वृद्धस्य आगमनवार्ता भवता कथं ज्ञाता? वृद्धस्य भवतः च कः सम्बन्धः इति पृष्टवती सुवर्चला। युवकः उच्चैः हसन्, सः न चोरः अपि तु मम सेवकः इति उक्तवान्। सः भवतः सेवकः स्यात् नाम चौर्यार्थं प्रवृत्तः चेत् चोरः एव भवति किल सः इति कोपेन पृष्टवती सुवर्चला। युवकः पुनः अपि हसन्, सः वस्तुतः चौर्यार्थं न आगतवान् एव, एतत् सर्वम् एकं रूपकम् इव इति उक्त्वा वस्तुस्थितिं निवेदितवान्। तस्य युवकस्य नाम मोहनाङ्गः इति। सप्ताहतः पूर्वं स्नेहितस्य विवाहार्थम् एतद् ग्रामम् आगतः सः सुवर्चलां दृष्ट्वा तस्याः आकारेण व्यवहारेण च आकृष्टः अभवत्। लक्षाधिपत्युः अद्वितीयपुत्रं मां परिणेतुम् एतस्याः योग्यता अस्ति वा न वा इति सः परीक्षितुम् इष्टवान्। आप्तद्वारा तस्याः कुलगोत्रादिकं विचार्य रमापतेः अनुपस्थितिं प्रतीक्षमाणः एवं नाटकम् आयोजितवान् आसीत् मोहनाङ्गः। एतत् सर्वं श्रुत्वा आश्चर्यचकितां सुवर्चलां मोहनाङ्गः उक्तवान्, मम परीक्षायां भवती सफलतया उत्तीर्णा इति। तत्कथम् इति उद्गच्छन्तं कोपं निगृह्णन्ती सुवर्चला पृष्टवती। तदा युवकः नटः इव हावभावम् अभिनयन्, वृद्धस्य आदरणेन भवत्याः उदरता, दया, वात्सल्यादयः, छुरिकां दृष्ट्वा अपि निर्भयेन स्थित्या भवत्याः धैर्यं, तस्य बन्धने भवत्याः चतुरता, समयस्फूर्तिः च निरूपिताः अभवन्। मम जीवनसहचारी भवितुं भवती अर्हा। भवत्याः विवाहार्थम् अहं सिद्धः अस्मि इति उक्तवान् मोहनाङ्गः। सेवकद्वारा एवं नाटकं किमर्थं कारितवान्? यदि भवान् एतादृशं नाटकम् अन्यत्र स्वयम् अभिनयेत् तर्हि लक्षशः रूप्यकाणि सम्पादयेत् इति वदन्ती सुवर्चला तथा गत्वा प्रकोष्ठस्य द्वारम् उद्घाटितवती। वृद्धः मन्दं बहिः आगत्य स्वयजमानस्य पृष्ठतः स्थितवान्। तदा सुवर्चला मोहनाङ्गं पश्यन्ती, भो महोदय, भवान् मम योग्यतापरीक्षां कृत्वा निर्णयमपि घोषितवान्। अहं चिन्तयामि एतत् मूर्खतापूर्णं कार्यमिति। अत्र शृणोतु।
एवम् अविचार्य किमपि किमपि कृतवन्तं भवन्तं ग्रामरक्षकस्य वशे यत् न अर्पितवती तत् मम औदार्यम्। लक्षाधिपतिं भवन्तं तर्जयन्ती इतः गन्तुं यत् सूचयन्ती अस्मि तत् मम धैर्यम्। भवन्तं परिणेतुं निराकुर्वती यत् अस्मि तत् मम बुद्धिमत्ता। ज्ञातं किल मम वास्तविकं स्वरूपम्? कृपया इतः गन्तुम् अर्हति भवान् इति उक्त्वा हस्तेन द्वारमार्गं सूचितवती। एतत् श्रुत्वा मोहनाङ्गः तस्य सेवकः च विवर्णौ जातौ। किमपि वक्तुम् अशक्तौ तौ ततः प्रस्थितौ। तत्समये द्वारे स्थितं रमापतिं दृष्ट्वा अपि अदृष्टवन्तौ इव गतवन्तौ। रमापतिः पुत्र्याः वचनानि श्रुतवान् आसीत्। सः अन्तः आगत्य पुत्रीं प्रीत्या पृष्टवान्, भवती एकाकिनी तिष्ठति इति स्मरन् रात्रेः अन्तिमयामे एव तद् ग्रामतः प्रस्थितवान् अहम्। अत्र तु विचित्रं दृष्टवान्। लक्षाधिपतिः परिणयेच्छया स्वयम् अत्र आगतवान्। तम् एवं कठोरवचनैः निन्दयित्वा प्रेषितवती किल भवती इति। ताता, धनमदः एतस्य। धनेन सर्वं सिद्ध्यति इति चिन्तयति सः। सः वदति, भवत्याः योग्यतापरीक्षार्थं नाटकं कृतं। भवती योग्यतापरीक्षायाम् उत्तीर्णा इति। मम इष्टानिष्टस्य प्रश्नः एव नास्ति अत्र। धनेन किं सः मां क्रेतुं शक्नोति? अहं तावत् सुलभलभ्या न इति उक्तवती सुवर्चला। रमापतिः किञ्चित् कालम् आलोच्य पुत्रीम् उक्तवान्, भवती मम बाल्यस्नेहितं रामभद्रं जानाति किल? प्रायः तस्य पुत्रं प्रभाकरम् अपि दृष्टवती स्यात् एव इति। जानामि किल इति उक्तवती सुवर्चला। ह्यः ततः एव आगन्तुम् आह्वानम् आगतम् आसीत्। सः रामभद्रः भवतीं स्नुषात्वेन प्राप्तुम् इच्छति। सः भवत्याः अभिप्रायं ज्ञातुम् इच्छति अपि। प्रभाकरः गुणी, योग्यः, श्रमशीलः च। विद्यमानायाम् अल्पभूमौ एव सः सुवर्णसदृशीं फलसमृद्धिं प्राप्नोति। किं तं परिणेतुम् इच्छति वा भवती इति पुत्रीं पृष्टवान् रमापतिः। अङ्गीकारं प्रदर्शयन्ती सुवर्चला मन्दहासपूर्वकं शिरः चालितवती। बाल्यस्नेहितस्य पुत्रः आत्मनः जामाता भविष्यति इति रमापतिः बहु सन्तुष्टः।